ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्म प्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतपिकेषु शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नरं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपमततितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः स्वाङ्गपदक्रमोपनिषदैर्ध्यायन्ति यं सामगाः। ध्यानावस्थितदद्गतेन मनसा पश्यन्ति यं योगिनो यस्यां दं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमुषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् वजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अतः षोडशोऽध्यायः। मैत्रेय उवाच इति ब्रुवाणं नृपतिं गायगा मुनिचोदिताः तुष्टुवुस्तुष्टमनस तद्वागमृतसेवया नालं वनं ये महिमानुवर्णने यो देववर्यो वदतारमाययां वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पदीनामपि बभ्रमूर्धियः अदाप्युदारश्रवसपृदोर्हरेः कलावतारस्य कदा मृदा धृदाः यदोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं विदन्महि एष धर्मभृतां श्रेष्ठो लोकं धर्मेऽनुवर्तयन् गोप्ता च धर्मसेतूनां शास्ता तत्परिदन्दिताम् एष वैलोकपालानां बिभर्त्येकस्तनौ तनुः काले काले यदा भागं लोकयोरुभयोर्हितं वसुकाल उपादत्ते काले चायं विमुञ्जति समसर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः तितिक्षत्यक्रमं वन्य उपर्याक्रमतामपि भूतानां करुणशश्वादार्तानां क्षितिवृत्तिमान् देवे वर्षत्यसौ देवो नरदेव वपुर्हरिः कृच्च प्राणा प्रजा ह्येष रेक्षित्यन्त्यञ्जसेन्द्रवत् आप्याययत्यतौ सौ लोकं वदनामृतमूर्तिनां सानुरागवलोकेन विशदस्मितचारुणाम् अव्यक्तवर्ष्मैतनिगूढकार्यो गम्भीरवेदा उपगुप्तवित्तः अनन्दमाहात्म्यगुणैकधाम पृथुप्रचेता इव संवृतात्मा दुरासदो दुर्विशः आसन्नोऽपि विदूरवद् नैवाभिवविदं शक्यो वेनारण्युदितो नलः अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासीन इवाध्यक्षो वायुरात्मा व्यदेहिनां नादण्ड्यं दण्डयत्येष सुदमात्मद्विषामपि दण्डयत्यात्मजमपि दण्ड्यं धर्मपदे स्थितः अस्या प्रहिततं चक्रं पृदो रामानसालजात्
वर्तते भगवानर्को यावत्तप्पदिगो गणैः रञ्जयिष्यति यल्लोकम् अयमात्मविचेष्टितैः अदामुमाहूराजानं मनोरञ्जककैः दृढव्रतः सत्यसन्धो ब्रह्मण्यो वृद्धसेवकः शरण्यः सर्वभूतानां मानदो दीनवत्सलः मातृभक्तिः परस्त्रीषु पत्न्यामर्द इवात्मनः प्रजासु पितृवत्सिग्धः कङ्कारो ब्रह्मव्याधिनाम् देहिनात्मामवत्प्रेष्ठक सुहृदानन्दिवर्धनक मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिरसाधुषु अयं तु साक्षात् भगवदस्त्रदीशक कूटस्थ आत्मा कलयावतीर्णक यस्मिन्न विद्या रचितं निरर्थकं पश्यति नाना त्वमभिप्रतीतम् अयं भुवो मण्डलमोदयादेर्गोप्तैकवीरो नरदेवनादक आस्थाय चैत्रं रथमातचापक पर्यस्यते दक्षिणदो यदार्ककाम् अस्मै नृपाला किल तत्र तत्र बलिं हरिष्यति स लोकपालाक मस्यन्द एषां स्त्रिय आदिराजं चक्रायुधं तद्यश उद्धरन्त्यक अयं महीं गां दुदुहेदिराजकां प्रजापतिर्वृत्तिकर प्रजानां यो लीलयाद्रीं श्वससारकोड्या बिन्दन् समां गामगरोद्यतेन्द्रकाम् विस्फुर्जयन्नागजवं धनुस्वयं यदा च रक्ष्मामविहस्यमाजौ तदा निलिल्यूर्दिशि दिश्यसन्दो लाङ्गूलममुद्यम यदा मृगेन्द्रका एषोऽश्वमेधान् शतमाजहार सरस्वती प्रादुरभावि यत्र अहाशीद्यस्य हयं पुरन्दरः शतक्रतुर्रश्चमवर्तमाने एष स्वसत्मोपवनन समेत्य सनत्कुमारं भगवन्तमेघम् आराध्य भक्त्या लभदामलं तद् ज्ञानं यदो ब्रह्मं ब्रह्म परं विदन्ति तत्र तत्र गिरस्तास्ता इति विश्रुतविक्रमः श्रोष्यत्यात्माश्रिताय गादाः पृदु पृदु पराक्रमः दिशो विजित्य प्रतिरुद्धचक्रः त्वजेसोत्पाडितलोकशल्यः सुरासुरेन्द्ररूपगीयमानः मानानुभावो भविता पतिर्भुवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे षोडशोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते थैंक यू।